मम प्रियाः देशवासिनः नमस्कारः। अद्य सः दिवसः आगतः एव यस्य कृते वयं सर्वे फेब्रुवारीतः प्रतीक्षमाणाः आस्म। अहं पुनः मन की बात माध्यमेन भवतां स्वीयानां परिवारजनानां मध्ये समागतः अस्मि। एका अतिप्रिया उक्तिरस्ति, इति विदा पुनर्मेलनाय। एतस्य अर्थः अपि तथैव प्रियः। यदहं पुनर्मेलितुम् अवकाशं गृह्णामि। अनया एव भावनया मया फेब्रुवरी मासे उक्तमासीत् यन्निर्वाचन परिणामानन्तरं पुनः मेलिष्यामि। अद्य च मन की बात इत्यनेन साकं पुनः भवतां मध्ये उपस्थितोऽस्मि। आशास्ति भवन्तः सर्वे कुशलिनः सन्ति। गृहे सर्वेषां स्वास्थ्यम् उत्तमं वर्तते। अधुना तु वर्षा ऋतुः अपि आगतः। यदा च वर्षा ऋतुः आगच्छति तदा मनः अपि प्रसन्नः जायते। अद्य प्रभृति वयं पुनरेकवारं मन की बात इत्यत्र तेषां देशवासिनां चर्चां करिष्यामः ये स्वीयकार्यैः समाजे देशे च परिवर्तनम् आपादयन्ति। वयं स्वीयायाः समृद्ध संस्कृतेः गौरवान्वितस्य इतिहासस्य विकसित भारतस्य च कृते विधीयमानानां प्रयासानामपि चर्चां करिष्यामः। सखायः फेब्रुवरी मासतः साम्प्रतं यावत् यदापि मासस्य अन्तिमः रविवासरः समीपमागच्छति स्म तदेवाहं भवद्भिः सह अस्य संवादस्य अत्यभावम् अनुभवामि स्म। परमहम् एतद्दृष्ट्वापि अतीव प्रसन्नः अभवम् यदेतेषु मासेषु भवद्भिः मह्यं कोटिशः सन्देशाः प्रेषिताः। मन की बात इति रेडियो कार्यक्रमः कतिपयमासेभ्यः अवसितः भवेत्, परं मन की बात इत्यस्य भावः देश समाजयोः सत्कार्याणि निस्वार्थ भावेन च विहितानि कार्याणि समाजे सकारात्मक प्रभावास्पदानि च कार्याणि सततं प्राचलन्त। निर्वाचन वृत्तानां मध्ये एतादृशीषु हृदयस्पर्शि वार्तास्वपि भवताम् अवधानम् अवश्यमेव लक्षितं स्यात्। सखायः अद्याहं देशवासिभ्यः धन्यवादमपि व्याहरामि यत्तैः अस्माकं संविधाने देशस्य च लोकतान्त्रिक व्यवस्थासु आत्मनः अखण्ड विश्वासः पुनरापादितः। 24तमस्य वर्षस्य निर्वाचनं विश्वस्य बृहत्तमम् अवर्तत। एतादृशं महन् निर्वाचनं विश्वस्य कस्मिन्नपि देशे कदापि नैव सञ्जातं यस्मिन् 65 कोटि जनाः मतदानं कृतवन्तः। अस्य कृते अहं निर्वाचनायोगं मतदान प्रक्रियया च सम्बद्धं प्रत्येकमपि जनं वर्धापयामि। मम प्रियाः देशवासिनः, अद्यतनः जून मासस्य 30तमः दिवसः अतीव महत्वपूर्णः अस्ति। एतद्दिनम् अस्माकम् आदिवासी भगिनी भ्रातरः हूलदिवसत्वेन आचरन्ति। दिवसोऽयं वैदेशिक शासकानाम् अत्याचाराणां प्रबल प्रतिरोधकयोः वीर सिद्धो कान्हू इत्यनयोः अदम्य शौर्येण सम्बद्धः अस्ति। वीराभ्यां सिद्धो कान्हुभ्यां सहस्रशः संथाली सहचरैः सम्भूय आङ्ग्लानां प्रबल विरोधः आचरितः आसीत्। अपि जानन्ति भवन्तः यदेतत् कदा सञ्जातम्? एषः संघर्षः भारतस्य प्रथम स्वातंत्र्य संग्रामतः अपि वर्षद्वय पूर्वं 55-उत्तर-1800 वर्षे अजायत। तदा झारखण्डस्य संथाल मंडले अस्माकम् आदिवासी भगिनी भ्रातरः वैदेशिकं शासनं विरुद्ध्य सशस्त्रं प्रतिकारं कृतवन्तः। आङ्ग्लीयैः अस्माकं संथालीयेषु भगिनी भ्रातृषु बहवः अत्याचाराः विहिताः। तेषु च अनेके प्रतिबन्धाः आरोपिताः। अस्मिन् संघर्षे अद्भुतं शौर्यं दर्शयन्तौ वीरौ सिद्धो कान्हू इत्येतौ हुतात्मनौ जातौ। झारखण्ड भूमेः एतयोः अमरपुत्रयोः बलिदानम् अद्यापि देशवासिनः उत्प्रेरयति। आगच्छन्तु संथाली भाषायां ताभ्यां समर्पितस्य गीतस्य अंशमेकं शृणुमः। सीधा कानू बोल बुया मनावे 29 जन जहाँ दिसमरिया मरंग दो सांताल हुलका सांताल हुंदो आंदोड़लेना इंग्रे कानून भंगोड़लेना जुमे बंजो एसपीटी एकेला गोयेना जंगारे पैगान साड़ी कने झाम
जा फूल को होले बुया होले होले। मम प्रियाः सखायः यद्यहं भवन्तं पृच्छामि यत् संसारे अमूल्य सम्बन्धः कः भवति तर्हि भवन्तः अवश्यमेव वदिष्यन्ति मातुः इति। अस्माकं सर्वेषां जीवने मातुः स्थानं सर्वोन्नतं भवति। माता प्रत्येकं दुःखं सोढ्वापि बालकं पोषयति। प्रत्येकं माता स्वसन्ततये विपुलस्नेहम् अर्पयति। जन्मदात्री मातुः एतद्वात्सल्यम् अस्मासु ऋणत्वेन भवति यस्य प्रतिशोधनम् अशक्यं भवति। मया चिन्तितं यद्वयं मात्रे किमपि दातुं तु न शक्नुमः परम् अन्यत् किमपि कर्तुं शक्नुमः वा? एतत् मनसि कृत्वा वर्षेऽस्मिन् विश्व पर्यावरण दिवसे विशेषम् अभियानमेकम् आरब्धम्। अस्य अभियानस्य नाम एक पेड़ माँ के नाम इत्यस्ति। मयापि आत्मनः मातुः नाम्ना वृक्षः रोपितः। मया सर्वे देशवासिनः विश्वस्य सर्वदेशानां च जनाः आहूताः सन्ति यत्ते मात्रा सम्भूय तस्याः नाम्ना वा वृक्षं रोपयन्तु। अहमेतद् दृष्ट्वा बहु प्रसन्नः अस्मि यन्मातुः स्मृतौ सम्मानार्थं वा वृक्षारोपणस्य अभियानं तीव्रगत्या प्रचलति। जनाः स्वमात्रा सम्भूय तस्याः चित्रेण वा सह वृक्षारोपणस्य चित्राणि सामाजिकमाध्यमेषु संविभाजयन्ति। धनिकाः स्युः दरिद्राः वा श्रमिकास्तु गृहिणी वा सर्वेपि स्वमातुः कृते वृक्षाणि रोपयन्ति। एतेन अभियानेन सर्वेभ्यः स्वमातरं प्रति स्नेहं प्रकाशयितुं समानावसरः उपस्थापितः। ते स्वीयचित्राणि #plant4mother अपि च #एक पेड़ माँ के नाम इति पटलयोः संविभाज्य अन्यान् अपि प्रेरयन्ति। सखायः अस्य अभियानस्य अन्यः अपि लाभः भविष्यति। पृथिवी अपि मातरमिव इव अस्माकं ध्यानं सन्धारयति। पृथ्वी माता एव अस्माकं सर्वेषां जीवनस्य आधारभूता अस्ति इति कृत्वा पृथ्वी मातुः पालनम् अस्माकमपि कर्तव्यमस्ति। मातुः नाम्ना वृक्षारोपणस्य अभियानेन अस्माकं मातुः सम्मानं तु भविष्यत्येव, सहैव पृथ्वी मातुः रक्षणमपि भविष्यति। विगतदशके सर्वेषां प्रयासैः भारते वनक्षेत्रस्य अपूर्वविस्तरः सञ्जातः। अमृतमहोत्सवकाले देशे 60,000 अमृतसरोवराः अपि निर्मिताः सन्ति। अधुना तथैव अस्माभिः मातुः नाम्ना वृक्षारोपणस्य अभियानं जवयितव्यमस्ति। मम प्रियाः देशवासिनः, प्रावृट्कालः देशस्य विभिन्नभागेषु द्रुतगत्या स्वीयवर्णानि प्रसारयति। वर्षाकालेऽस्मिन् सर्वेषां गृहे यस्य अन्वेषणम् आरब्धमस्ति तत् छत्रमस्ति। अद्य मन की बात माध्यमेन अहं भवद्भ्यः विशेषप्रकारकस्य छत्रस्य विषये सूचयितुमिच्छामि। एतानि छत्राणि अस्माकं केरलदेशे सज्जीक्रियन्ते। वस्तुतः केरलसंस्कृतौ छत्राणां विशेषं महत्त्वमस्ति। छत्राणि तत्रत्यानां बह्वीनां परम्पराणां संस्काराणां च महत्त्वाधायंशत्वेन भवन्ति। परं येषां छत्राणां विषये अहं वदामि तानि कार्थुम्बिछत्राणि सन्ति। तेषां च निर्माणं केरलस्य अट्टापडिनगरे भवति। एतानि वर्णमयानि छत्राणि अतीव भव्यानि भवन्ति। एतेषां वैशिष्ट्यमस्ति यदेतानि छत्राणि केरलस्य अस्माकम् आदिवासी भगिनीभिः निर्मितानि सन्ति। अद्य देशे सर्वत्र एतेषां छत्राणाम् अभियाचनम् एधमानमस्ति। तेषां विक्रयः अन्तर्जालमाध्यमेनापि जायते। एतानि छत्राणि वट्टालक्की सहकारी कृषिसङ्घस्य पर्यवेक्षणे निर्मितानि भवन्ति। अस्य सङ्घस्य नेतृत्वं महिलाशक्त्या निभाल्यते। महिलानां नेतृत्वे अट्टापडिनगरस्य आदिवासी समुदायेन उद्यमशीलतायाः अद्भुतम् उदाहरणं स्थापितमस्ति। अनेन सङ्घेन वेणुहस्तशिल्पेकांशः अपि स्थापितः अस्ति। अधुना एते जनाः अल्पांशविक्रयकेन्द्रं पारम्परिकविपणिम् अपि उद्घाटयितुं सज्जाः वर्तन्ते। तेषाम् उद्देश्यं न केवलं स्वीयानां छत्रादीनाम् उत्पादानां विक्रयः अस्ति, परं विश्वं प्रति स्वीयपरम्परायाः संस्कृतेः च परिचयः अप्यस्ति। अद्य कार्थुम्बिछत्राणि केरलस्य लघुग्रामादारभ्य बहुराष्ट्रीयेषु समवायेष्वपि प्रचलितानि जातानि। लोकल फॉर वोकल इत्यस्य श्रेष्ठतरम् उदाहरणम् इतः परं किं भवितुम् अर्हति। मम प्रियाः देशवासिनः,
आगामिनि मासे तस्मिन् समये पेरिस् ओलम्पिक् क्रीडानाम् आरम्भः सम्भविता। मम विश्वासः अस्ति यत् भवन्तः सर्वेपि ओलम्पिक् क्रीडासु भारतीय क्रीडकानाम् उत्साहवर्धनार्थं प्रतीक्षमाणाः स्युः। अहम् ओलम्पिक् क्रीडासु भारतीय दलं प्रति शुभकामनाः प्रकटयामि। अस्माकं मनस्सु टोक्यो ओलम्पिक् स्पर्धायाः स्मृतयः प्रत्यग्राः वर्तन्ते। टोक्यो नगरे अस्माकं क्रीडकानां प्रदर्शनेन प्रत्येकं भारतीयस्य हृदयं विजितमासीत्। टोक्यो ओलम्पिक् क्रीडायाः अनन्तरम् अस्माकं क्रीडकाः पेरिस् ओलम्पिक् क्रीडानां कृते सज्जतायाम् अतिव्यग्राः अवर्तन्त। एतैः क्रीडकैः सम्भूय प्रायः 900 अन्ताराष्ट्रियस्पर्धासु भागः गृहीतः। एषा अतीव महती संख्या अस्ति। सखायः पेरिस् ओलम्पिक् क्रीडासु केचन विषयाः प्रथमवारम् उपस्थिताः भविष्यन्ति। शूटिंग इति लक्ष्यवेध क्रीडायाम् अस्माकं क्रीडकानाम् उत्कलिता प्रतिभा सम्मुखी भवति। टेबल टेनिस् क्रीडायां पुरुष महिलानां द्वयोः अपि दलयोः चयनं जातम्। भारतीये लक्ष्यवेध दले अस्माकं लक्ष्यवेधिकाः कन्याः अपि समाविष्टाः वर्तन्ते। समयेऽस्मिन् मल्लयुद्ध अश्वारोहण स्पर्धासु अस्माकं दलस्य क्रीडकाः तास्वपि श्रेणीषु स्पर्धां करिष्यन्ति येषु ते कदापि संवलिताः नावर्तन्त। अनेन भवन्तः अनुमानं कर्तुं शक्नुवन्ति यदस्मिन् समये वयम् एतासु क्रीडासु उत्साहस्य भिन्नस्तरम् अनुभविष्यामः। भवद्भिः स्मृतं भवेत् यत् कतिपयमासपूर्वं विश्व पैरा एथलेटिक्स चैंपियनशिप क्रीडासु अस्माकं प्रदर्शनं सर्वोत्तमम् अवर्तत। तत्रैव अस्माकं क्रीडकैः चतुरंग बैडमिंटन क्रीडयोः ध्वजः उत्तोलितः आसीत्। अधुना समग्र देशः आशान्वितः अस्ति यदस्माकं क्रीडकाः ओलम्पिक् क्रीडास्वपि उत्तमं प्रदर्शनं करिष्यन्ति। एतासु क्रीडासु वयं पदकानि तु प्राप्नुमः एव, सहैव देशवासिनां च हृदयमपि जिष्यामः। आगामि दिनेषु अहं भारतीयदलेन सह मेलनस्य अवसरम् अवाप्स्यामि। अहं भवतः पक्षतः तेषां प्रोत्साहनमपि व्याहरिष्यामि। अस्तु, समयेऽस्मिन् अस्माकं प्रोत्साहनसङ्केतः #cheer4bharat इत्यस्ति। अस्य सङ्केतस्य माध्यमेन अस्माभिः स्वीयानां क्रीडकानाम् उत्साहवर्धनं प्रोत्साहनं च कर्तव्यं भविष्यति। अतः गतिं निर्वाहयन्तु। भवताम् एतत् सन्नद्धत्वं भारतस्य कौतुकं विश्वे प्रदर्शयितुं साहाय्यं करिष्यति। मम प्रियाः देशवासिनः, अहं भवतः सर्वान् ध्वन्यङ्कितम् अंशमेकं श्रावयामि। रेडियो कुवैत FM 93.3 से हिंदी शो नमस्ते कुवैत। एक ऐसा कार्यक्रम जिसमें हम बात करेंगे कुवैत भारत संबंध के बारे में, कुवैत भारत संस्कृति के बारे में और उस रिश्ते के बारे में जो दोनों देशों को अलग अलग क्षेत्रों में जोड़ता है। एतं रेडियो कार्यक्रमं श्रुत्वा भवन्तः अपि आश्चर्यान्विताः जाताः स्युः। आयान्तु एतस्मिन् विषये सर्वम् अपि अत्रैव कथयामि। वस्तुतः एषः कुवैत देशस्य रेडियो प्रसारणस्य अंशः अस्ति। अधुना भवन्तः चिन्तयेयुः यत् प्रकरणम् अस्ति उपस्थापितं कुवैत देशीयं, तत्र च हिंदी भाषा कुतः समागता। वस्तुतः कुवैत प्रशासनेन स्वीयायां राष्ट्रिय रेडियो इति आकाशवाण्यां विशिष्टः कार्यक्रमः एकः समारब्धः अस्ति। स च अस्ति हिंदी भाषिकः। कुवैत रेडियो इत्यत्र प्रतिरविवासरम् एतस्य हिंदी कार्यक्रमस्य अर्धहोरावधिकं प्रसारणं भवति। एतस्मिन् कार्यक्रमे भारतीय संस्कृते विविधाः वर्णाः स्वरूपाः वा समाविष्टाः भवन्ति। अस्माकं चलच्चित्राणि, कलाजगत् सम्बद्धाः च चर्चाः तत्र भारतीय समुदाये अत्यन्तं लोकप्रियाः सन्ति। अहं तु एवमपि सूचितः यत् कुवैत देशस्य स्थानीयाः जनाः अपि एतस्मिन् कार्यक्रमे रुचिं सन्धारयन्ति। अहं कुवैत प्रशासनाय तत्रत्य निवासिभ्यः च हृदयेन धन्यवादभावं प्रकटयामि, यैः उत्तमः पदक्रमः एषः समारब्धः। सखायः,
अद्यत्वे विश्वस्मिन् अस्माकं संस्कृते यथा गौरवगानं जायते तेन कः भारतीयः न स्यात् प्रसन्नः। यथा नाम तुर्कमेनिस्तान देशे ऐषमा मई मासे तद्देशस्य राष्ट्रियकवेः 300तमी जन्मजयन्ती आमानिता। एतस्मिन् अवसरे तुर्कमेनिस्तान देशस्य राष्ट्रपतिः अधिविश्वं प्रसिद्धानां 24 कवीनां प्रतिमानाम् अनावरणं कृतवान्। एतासु च एका प्रतिमा गुरुदेव रवीन्द्रनाथ ठाकुरस्य अपि अस्ति। एतद्धि गुरुदेवस्य सम्माननं वर्तते, भारतस्य च सम्माननम् अस्ति। एवं प्रकारेण जून मासे कैरेबियन द्वीपसमूहस्य सूरिनाम, सेंट विंसेंट एंड द ग्रेनाडाइन्स इत्येताभ्यां द्वाभ्यां देशाभ्यां भारतीयं रिक्थमाहात्म्यं सोल्लासं सोत्साहं च आमानितम्। सूरिनाम देशे हिन्दुस्थानीय समुदायः प्रत्येकं 5 वर्षाणाम् अनन्तरं जून मासस्य 5 दिनाङ्कं भारतीयागमन दिवसरूपेण किं च प्रवासी दिनरूपेण आचरति। अत्र तु हिंदीं समेत्य उपभाषां भोजपुरीम् अपि विशेषतया लोकाः वदन्ति। सेंट विंसेंट एंड द ग्रेनाडाइन्स इत्यस्मिन् देशे निवसताम् अस्माकं भारतीयमूलस्य भगिनीभ्रातॄणां संख्या प्रायः 6,000 अस्ति। ते सर्वे अपि अस्माकं रिक्थे अत्यन्तं गर्वम् अनुभवन्ति। जून मासस्य प्रथमे दिनाङ्के ते सर्वे भारतीय रिक्थदिवसं हर्षोल्लासेन आचरितवन्तः। अनेन हि तेषां गौरवभावना ज्ञाता अस्ति। विश्वस्मिन् भारतीय रिक्थस्य अथ संस्कृतेः यदा एतादृशः विस्तरः दृश्यते तदा प्रत्येकं भारतीयः गर्वम् अनुभवति। सखायः एतस्मिन् मासे विश्वस्मिन् 10मः योगदिवसः सोत्साहम् आचरितः। अहमपि जम्मू काश्मीरस्थे श्रीनगरे आयोजिते योग कार्यक्रमे सम्मिलितः जातः। काश्मीरे युवभिः सह भगिन्यः कन्याः अपि योग दिवसीये आयोजने अहमहमिकया सहभागं कृतवत्यः। यथा यथं योग दिवसस्य आयोजनक्रमः वर्धमानः अस्ति तथा तथं नूतनानि कीर्तिमानानि जायमानानि सन्ति। विश्वस्मिन् योग दिवसेन उत्कृष्टाः उपलब्धयः अवाप्ताः सन्ति। सऊदी अरब इत्यत्र प्रथमवारम् एका महिला अल हनौफ साद नामधेया सामान्य योगाभ्यासक्रमस्य नेतृत्वं कृतवती। एतत् तावत् प्रथमवारमस्ति यदा कापि सऊदी महिला कस्मिंश्चित् मुख्य योगसत्रे निर्देशनम् अकरोत्। इजिप्ट देशे ऐषमः योग दिवसावसरे एकस्याः चित्रप्रतियोगितायाः आयोजनम् अभवत्। नीलनद्याः तीरे रेड सी इत्यस्य तटेषु अथ च पिरामिड् इति ज्यामितीयाकृतीनां समक्षं योगासनाभ्यासं कुर्वतां लक्षशः जनानां चित्राणि अत्यन्तं लोकप्रियाणि जातानि। स्वीयायै मार्बल बुद्ध स्टैच्यू इति प्रस्तर विशेषेण निर्मितायै बुद्ध प्रतिमायै म्यांमार देशस्य माराविज्या पैगोडा कॉम्प्लेक्स इत्याख्यः परिसरः विश्व प्रसिद्धः अस्ति। अत्रापि जून मासस्य 21 दिनाङ्के उत्कृष्टस्य योग सत्रस्य आयोजनम् अभवत्। बहरीन इत्यत्र दिव्यांगबालेभ्यः विशिष्टस्य वर्गस्य आयोजनम् अभवत्। श्रीलंका देशे यूनेस्को संस्थया उद्घोषिते रिक्तस्थले प्रसिद्धे गोल्फ फोर्ट इत्यत्रापि एकम् अविस्मरणीयं योगसत्रम् आयोजितम्। संयुक्त राज्य अमेरिका देशस्य न्यूयॉर्क नगरस्थिते ऑब्जर्वेशन डेक इत्यत्रापि जनाः योगाभ्यासं कृतवन्तः। मार्शल आइलैंड्स इत्यत्रापि प्रथमवारं बृहत्स्तरे आयोजिते योग दिवस कार्यक्रमे तत्रत्यः राष्ट्रपतिवर्यः सहभागम् अकरोत्। भूटान देशस्य राजधान्यां थिम्पू नगर्यां योग दिवसाचरणपरः महाकार्यक्रमः संवृत्तः, यस्मिन् मम मित्रं प्रधानमन्त्री च टॉबगेः अपि सम्मिलितः जातः। अर्थात् विश्वस्य प्रतिकोणं योगाभ्यासं कुर्वतां जनानां विहङ्गमदृश्यम् अस्माभिः दृष्टम्। अहं योग दिवस कार्यक्रमेषु सहभागकर्तॄन् सर्वसहयोगिनः प्रति हृदयपूर्वकं कृतज्ञतां प्रकटयामि। भवतः च सर्वान् प्रति पुरातनः मम आग्रहः अस्ति, योगः केवलम् एकदिवसीयाभ्यासत्वेन न स्वीकरणीयः। अस्माभिः नियमितरूपेण योगः आचरणीयः। एतेन भवन्तः सर्वे स्वजीवने सकारात्मक परिवर्तनानि अवश्यम् अनुभविष्यन्ति। सखायः भारतस्य बहवः उत्पादाः विश्वस्मिन् तथा प्रसिद्धाः सन्ति, येषाम् अत्यन्तं पृच्छा याचना वा भवति।
यदा च वयं भारतस्य कमपि स्थानीयोत्पादं वैश्विकस्तरे पश्यामः तदा अस्माकं गर्वानुभूतिः स्वाभाविकी भवति। एतादृशः एकः उत्पादः अस्ति अराकु कॉफी इति। अराकु कॉफी इति आन्ध्रप्रदेशस्य अल्लूरी सीतारामराजु जनपदे प्रभूतमात्रायाम् उत्पद्यते। एतत् पेयं स्वीयाय उत्तमस्वादाय सुगन्धाय च प्रसिद्धमस्ति। अराकु कॉफी इत्यस्य कृषिं प्रायः 1,50,000 आदिवासी परिवाराः कुर्वन्तः सन्ति। अराकु कॉफी इति पेयं शीर्षस्थानं नेतुं गिरिजन कोऑपरेटिव इति समवायस्य महती भूमिका अस्ति। एतेन समवायेन अत्रत्यान् कृषकभ्रातॄन् भगिनीः च एकत्र आनीय कार्यार्थं योजिताः अथ च अराकु कॉफी इत्यस्य कृषिं कर्तुम् एते प्रोत्साहिताः, येन एतेषां कृषकाणाम् आयः अत्यभिवृद्धः जातः। एतस्य महान् लाभः कोंडा डोरा इत्याख्याय आदिवासी समुदायाय अभवत्। आयेन सह ते सम्मानयुतं जीवनमपि अध्यगच्छन्। स्मराम्यहम् एकवारं विशाखापत्तनम इत्यत्र आन्ध्रप्रदेशस्य मुख्यमन्त्रिणा चन्द्रबाबू नायडू गारुवर्येण सह एतत् कॉफी पेयम् आस्वादयितुम् अवसरं प्राप्तवान्। एतस्य स्वादविषये मा पृच्छन्तु, अत्युत्कृष्टमस्ति इदं कॉफी पेयम्। अराकु कॉफी इति पेयम् अनेकान् वैश्विक पुरस्कारान् प्राप्नोत्। दिल्ली नगरे सम्पन्ने G20 इति 20 देशीये शिखर सम्मेलने अपि एतत् कॉफी पेयं सर्वेषां मनांसि आकृष्टवत्। भवन्तः अपि यथावसरम् अराकु कॉफी इति कॉफी पेयस्य आनन्दम् अवश्यं स्वीकुर्वन्तु। सखायाः स्थानीयोत्पादान् वैश्विकस्तरं यावत् आनेतुम् अस्माकं जम्मूकाश्मीरवासिनः अपि पृष्ठतः न सन्ति। विगते मासे जम्मूकाश्मीरेण यत् कृतं तत् समग्र देशवासिभ्यः उदाहरणरूपं जातम्। अत्र पुलवामा इत्यतः स्नो पीस् इति हिमहरेणूनां प्रथमम् उत्पाद संकलनं लण्डन नगरं प्रेषितम् आसीत्। केचन जनाः चिन्तितवन्तः यत् काश्मीरे उत्पाद्यमानानां वैदेशिक शाकानाम् अङ्कनं किमर्थं न विश्वमानचित्रे कुर्याम। कुतो विलम्बः? झटिति एव चकूरा ग्रामस्य अब्दुल राशिद मीर वर्यः एतदर्थं सर्वतः अग्रे आगतः। सः ग्रामस्य अन्य कृषकाणां भूमिमपि योजयित्वा स्नो पीस् इति हिमहरेणूनाम् उत्पादनम् आरब्धवान्। ततः च कालान्तरे स्नो पीस् इति उत्पादः काश्मीरतः लण्डन नगरं यावत् प्रापितः। एषा सफलता जम्मूकाश्मीरवासिभ्यः समृद्धेः नूतनानि द्वाराणि समुद्घाटयत्। अस्माकं देशे एतादृशानां विशिष्टोत्पादानाम् अभावः नास्ति। भवन्तः एतादृशान् उत्पादान् #myproductmypride इति विलिख्य अवश्यं प्रसारयन्तु। अहम् एतस्मिन् विषये आगामिनी मन की बात प्रसारणे अपि चर्चां करिष्यामि। मम प्रियाः देशवासिनः, अद्य अहं किञ्चित् चर्चां संस्कृत भाषायाम् आरभे। भवन्तः चिन्तयन्तः स्युः यत् मन की बात कार्यक्रमे अहं सहसा संस्कृतेन किमर्थं वदनस्मि। एतस्य विशिष्टं कारणम् अस्ति। अद्यास्ति संस्कृतेन सम्बद्धः अवसरविशेषः। अद्य जून मासस्य 30 दिनाङ्के एव आकाशवाण्याः संस्कृतवार्ता प्रसारणं 50 वर्षाणि पूर्णतां नयति। 50 वर्षेभ्यः सततम् एतेन वार्ता प्रसारण कार्यक्रमेण जनाः संस्कृतेन सह सम्पृक्तीकृताः वर्तन्ते। अहम् आकाशवाणी परिवाराय स्वीयाः मङ्गलकामनाः प्रयच्छामि। सखायः प्राचीन भारतीय ज्ञानस्य विज्ञानस्य च प्रगत्यै संस्कृतस्य महती भूमिका अस्ति। अद्य समयः अस्ति यदा वयं संस्कृतस्य अपि सम्माननं कुर्याम, अथ एतां भाषां दैनिक जीवनेन सह योजयेम। अद्यत्वे एतादृशम् एव प्रयासं बेंगलुरु नगरे बहवः जनाः कुर्वन्तः सन्ति। बेंगलुरु नगरस्थितम् अस्ति एकं लघु उद्यानं कब्बन पार्क इति नामधेयम्। एतस्मिन् उद्याने समीपवर्तिभिः जनैः नूतना एका परम्परा आरब्धा अस्ति। अत्र सप्ताहे एकदिनम् अर्थात् प्रतिरविवासरं बालाः, युवानः, वृद्धाश्च सर्वेपि परस्परं संस्कृतेन सम्भाषन्ते।
न एतावदेव अत्र चर्चा विचार भाषणादीनां सत्राणि अपि संस्कृतेन एव आयोज्यन्ते। एतस्य उपक्रमस्य नाम अस्ति संस्कृत वीकेंड इति। एतस्य उपक्रमस्य आरम्भम् अन्तर्जालपुटद्वारा समष्टि गुब्बीवर्या अकरोत्। कतिपयदिनेभ्यः पूर्वम् आरब्धः एषः प्रयासः बेङ्गलुरुवासिनां मध्ये शीघ्रमेव अत्यन्तं लोकप्रियः जातः। यदि वयं सर्वे एतादृशैः प्रयासैः सह युक्ताः भवामः तर्हि विश्वस्य प्राचीनया वैज्ञानिक्या च भाषया अनया वयम् अस्मान् बहु किमपि शिक्षितुं शक्नुमः। मम प्रियाः देशवासिनः, मन की बात प्रसारणस्य एतस्मिन् अंके भवद्भिः सह मेलनं सुष्ठु जातम्। अधुना एषः मेलनक्रमः पुनरपि पूर्ववत् प्रचलिष्यति। अधुना एकस्य सप्ताहस्य अनन्तरं पवित्रा रथयात्रा समारभेत। मम कामना अस्ति यत् महाप्रभोः जगन्नाथस्य कृपा सर्वेषु देशवासिषु सदैव भवतात्। अमरनाथ यात्रापि अधुना आरब्धा अस्ति। अथ आगामिषु कतिपयेषु दिनेषु एव पण्ढरपुरवारी इत्यपि समारभेत। अहम् एतासु यात्रासु सहभागिनः सर्वानपि श्रद्धालून् प्रति शुभकामनाः प्रकटयामि। अग्रे कच्छी नववर्ष आषाढ़ी बीज इत्येतत् पर्व अपि अस्ति। एतेभ्यः सर्वेभ्यः पर्वोत्सवेभ्यः अपि मम पक्षतया अनन्ताः शुभकामनाः। मम विश्वासः अस्ति यत् संवर्धनपरैः विकासकार्यैः सम्बद्धान् कार्यक्रमान् भवन्तः अवश्यं मह्यं प्रेषयिष्यन्ति। अहम् अग्रिमे मासे भवद्भिः सह पुनः मेलनार्थं प्रतीक्षमाणः अस्मि। तावता भवन्तः स्वीयपरिवारस्य च अवधानं कुर्वन्तु। बहुशः धन्यवादाः। नमस्कारः।